कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। अथ चतुर्थोऽध्यायः। श्रीभगवानुवाच परं भूय प्रवक्ष्यामि ज्ञानानं ज्ञानमुत्तमं यजिवद्वामनया सर्वे परं सिद्धिममितो गतः। इदं ज्ञानमुपाश्रित्य मम साधर्म्यः आगतः सर्वे सर्गेऽपि नोपजायन्ते प्रलये न व्यथयन्ति च। मम योनिर्ब्रह्म महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं शाम्भवः सर्वोत्थानं ततो भवति भारतः। सर्वयोगिनुषु कौन्तेय मूर्तयः सम्भवन्ति यः तासां ब्रह्म महद्योनिनरः बीजप्रदः पिता। सत्वं रजस्तमस्तमः इति गुणः प्रकृतिः सम्भवः यवतनन्दे महाबाहो देहे देहेनामभ्ययां तत्र सत्वं निर्मलत्वः प्रकाशमकन्नामयं शोकः सङ्गेन बध्नान्ति ज्ञानसङ्गेन च नघ रजोः रागात्मकं वृद्धि तृष्णासङ्ग समुद्भवम् ये तन्निवदनाति कौन्तेय कर्मसङ्गेन देहिनां तस्मात्त्वा ज्ञानसंवृद्धि मोहनं सर्वदेहिनां प्रमादालस्य निन्द्राभिश्च तन्निबध्नान्ति भारतः। सत्वं सुखे सञ्जायन्ते रजः कर्माणि भारतः ज्ञानामावृत्य तु तमः प्रमादे सञ्जयत इत्युत रजस्तमश्चाभिभूय सत्वं भवति भारतः। रजः सत्वं तमश्चैव तमः सत्वं रजस्तमः तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्याद्विवृद्धिं सत्वमित्युतः लोभप्रवृत्तिरारम्भः कर्मणामशमः स्पृशा रजस्येतानि जायन्ते विवृद्धे भरतर्षभः। प्रकाशोऽस प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते वृद्धिः कुरु नन्दन। यदा सत्त्वे प्रवृत्ते तु प्रलयं याति देहभृत् तदोत्तमविदां लोकानमलान् प्रतिपाद्यते। रजसे प्रलयं गत्वा कर्मसङ्गिषु जायते तदा प्रलनीयस्तातमसि मूढयोनिषु जायते। कर्मणः सकृतस्याहो सत्त्वैकं निर्बलं फलं रजसस्तु फलं दुःखमज्ञानं तमसः फलम्। सत्त्वं सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहो तमसो भवतो ज्ञानमेव च। ऊर्ध्वं गच्छन्ति सत्त्वस्तः मध्ये तिष्ठन्ति राजसः जगन्यागुणप्रवृत्तिस्तथा अधो गच्छन्ति तामसः। नान्यं गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यश्च परं वेति मद्भावं सोऽधिगच्छति। जन्म गुणानेतानतीत्य येत्रेन्द्रियैः देहसमुद्भवान् जन्म मृत्युजरा दुःखैर्विमुक्तो मृतमश्नुते। श्री अर्जुनवाच कलिर्गस्त्रीं गुणान्नेतान्नीतितो भवति प्रभो किमाचार कथं चैतास्त्री गुणान्नतिः प्रवर्तते श्रीभगवानुवाच प्रकाशं च प्रकृतिं च मोहमेव च पाण्डव न दोष्टिं प्रावृत्तितानि न वृत्त्यानि काङ्क्षति। उदासीनो गुणैर्यो न विचाल्यते गुणाः वर्तन्ते इत्येव योः उत्तिष्ठति नेङ्गते। समदुःखसुखं स्वास्थसमलोष्टामकाञ्चनः तुल्यप्रियो प्रियो धीरस्तुल्यनिन्दास्तमसंस्तुतिः मानापमानयोस्तुल्यस्तुल्यो मित्रारिपक्षयोः सर्वारम्भा परित्यागी गुणातीतः स उच्यते। मां च यो व्याधिं चारेण भक्तियोगेन सेवते सगुणान् समातीत्येतान् ब्रह्मभूयाय कल्पते।
ब्रह्माणो हि प्रतिष्ठाः ममृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च श्रीः तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोः नाम चतुर्थो कृष्णार्पणमस्तु।